श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं श्रीविघ्नेश्वराय नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीपति धीनावमित्र्यवतु श्रीसरस्वत्यै नमः। ओं सुमुखश्चैकरन्धश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशीतानि नामानि पठे शृणुयादपि विद्यारम्भे विपाहेश प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्त्रजायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे। ओं स्वस्ति श्री कृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिषष्टिसंवत्सराणां मध्ये क्रोधिनामवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य नवम्यां तिथौ भौमवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायां एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः नन्दिनीनां याः ज्येष्ठानक्षत्रे वृश्चिकराशौ जाता याः शान्तकुमारनामधेयस्य श्रवणानक्षत्रे जातस्य भीमप्प यमनप्प होसमनिनामधेयस्य स्वातिनक्षत्रे जातस्य उमेशनामधेयस्य रोहिणीनक्षत्रे जातस्य विश्वनाथनामधेयस्य मंजुनाथनामधेयस्य विश्वानामधेयस्य कृत्तिकानक्षत्रे जातस्य निकेतननामधेयस्य अश्विनीनक्षत्रे जातस्य सन्तोषनामधेयस्य कृत्तिकानक्षत्रे जातस्य रूपानाम्न्याः अश्विनीनक्षत्रे जातायाः लावण्यानाम्न्याः भरणीनक्षत्रे जातायाः सङ्गीतानाम्न्याः शतभिषानक्षत्रे जातायाः किञ्चनाजुनामधेयस्य पुनर्वसुनक्षत्रे जातस्य सतीशनामधेयस्य शतभिषानक्षत्रे जातस्य श्वेतानाम्न्याः भरणीनक्षत्रे जातायाः रवि मोटनामधेयस्य रोहिणीनक्षत्रे जातस्य नागराज विनायक वडोनिनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य राघवेन्द्रनामधेयस्य राजानामधेयस्य हस्तानक्षत्रे जातस्य दाक्षायणीनाम्न्याः अश्विनीनक्षत्रे जातायाः जानकीनाम्न्याः रोहिणीनक्षत्रे जातायाः शिवशङ्करनामधेयस्य अश्विनीनक्षत्रे जातस्य सविता नामधेयस्य नाम्न्याः शतभिषानक्षत्रे जातायाः सन्तोषबसवराज केलूरनामधेयस्य मूलानक्षत्रे जातस्य चन्द्रशेखरनामधेयस्य चन्द्रोनाम्न्याः नामधेयस्य अश्विनीनक्षत्रे जातस्य चन्नगिरिनामधेयस्य रेवतीनक्षत्रे जातस्य सुमाराणीनाम्न्याः धनिष्ठानक्षत्रे जातायाः शिल्पानाम्न्याः उत्तराषाढानक्षत्रे जातस्य महादेव रोडगिनामधेयस्य ज्येष्ठानक्षत्रे जातस्य सन्तोषकुमारनामधेयस्य शतभिषानक्षत्रे जातस्य सुशीलाकृष्णनामधेयस्य शतभिषानक्षत्रे जातस्य सुषित पूजारी नामधेयस्य चित्तानक्षत्रे जातस्य चन्नबसवस्वामी हिरेमठनामधेयस्य रेवतीनक्षत्रे जातस्य विजयकुमारनामधेयस्य रोहिणीनक्षत्रे जातस्य गिरीशनामधेयस्य आर्द्रानक्षत्रे जातस्य रतनपूजानामधेयस्य ज्येष्ठानक्षत्रे जातस्य रञ्जीत गणेशनायकनामधेयस्य हस्तानक्षत्रे जातस्य सुप्रीम सोवण्डनवरनामधेयस्य आर्द्रानक्षत्रे जातस्य जयदीप घोरपडेनामधेयस्य मूलानक्षत्रे जातस्य प्रकाशनामधेयस्य आर्द्रानक्षत्रे जातस्य कुशाल ज्ञानेशनामधेयस्य आर्द्रानक्षत्रे जातस्य विनयकुमारनामधेयस्य उत्तराषाढानक्षत्रे जातस्य भरतेशनामधेयस्य ज्येष्ठानक्षत्रे जातस्य भास्करनामधेयस्य रोहिणीनक्षत्रे जातस्य नवीननामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य मंजुनाथनामधेयस्य गौरवनामधेयस्य धनिष्ठानक्षत्रे जातस्य वीरेश विश्वकर्मनामधेयस्य अश्विनीनक्षत्रे जातस्य पवना जगदीशनामधेयस्य अनुराधानक्षत्रे जातस्य शरत्कुमारनामधेयस्य मूलानक्षत्रे जातस्य
सुरेशनामधेयस्य हस्तानक्षत्रेणादस्य भास्करमहारुद्र पप्पावडिगेरनामधेयस्य रेवतीनक्षत्रेणादस्य मल्लिनाथनामधेयस्य मृगशिरानक्षत्रेणादस्य कान्तप्पनामधेयस्य भृणीनक्षत्रेणादस्य सौम्यालोकेशनामधेयस्य शतभिषानक्षत्रेणादस्य रामय्यनामधेयस्य स्वातिनक्षत्रेणादस्य सञ्जयनामधेयस्य आश्लेषानक्षत्रेणादस्य लिखितेशनामधेयस्य भृणीनक्षत्रेणादस्य कुमारनामधेयस्य आर्द्रानक्षत्रेणादस्य गुरुदेवनामधेयस्य धनिष्ठानक्षत्रेणादस्य सुधामनामधेयस्य रेवतीनक्षत्रेणादस्य योगेश्वरीनाम्न्याः मूलानक्षत्रेणादस्य शशिधरनामधेयस्य रेवतीनक्षत्रेणादस्य अनितालक्ष्मीनाम्न्याः अश्विनीनक्षत्रेणादायाः नितिनकुमारनामधेयस्य ज्येष्ठानक्षत्रेणादस्य फणराजनामधेयस्य प्रदीपनामधेयस्य हस्तानक्षत्रेणादस्य प्रशान्तनामधेयस्य पूर्वाषाढानक्षत्रेणादस्य नमृतानाम्न्याः पूर्वाभाद्रानक्षत्रेणादस्य जगदीशनामधेयस्य श्रवणानक्षत्रेणादस्य मञ्जुनाथनामधेयस्य गजमागडिनामधेयस्य अश्विनीनक्षत्रेणादस्य मल्लिकार्जुनामधेयस्य मघानक्षत्रेणादस्य आश्रितानाम्न्याः अश्विनीनक्षत्रेणादायाः समर्थ सुनील जोरापुरनामधेयस्य विशाखानक्षत्रेणादस्य यशवन्तनागप्पनायकनामधेयस्य ज्येष्ठानक्षत्रेणादस्य हरीशनामधेयस्य मघानक्षत्रेणादस्य चेतनकुमारनामधेयस्य रेवतीनक्षत्रेणादस्य सुब्रह्मण्यनामधेयस्य मघानक्षत्रेणादस्य केवी कुट्रेशनामधेयस्य रेवतीनक्षत्रेणादस्य मोनिकानाम्न्याः अश्विनीनक्षत्रेणादायाः यशिकानाम्न्याः ज्येष्ठानक्षत्रेणादायाः अरुणानाम्न्याः उत्तराषाढानक्षत्रेणादस्य आनन्दकुमारनामधेयस्य हस्तानक्षत्रेणादस्य सङ्गमेशमेणसिनकायनामधेयस्य पूर्वाषाढानक्षत्रेणादस्य मञ्जुनाथनामधेयस्य आश्लेषानक्षत्रेणादस्य आश्लेषानाम्न्याः चित्तानक्षत्रेणादस्य जातायाः सञ्जू पाण्डप्प हडगिनाळनामधेयस्य भरणीनक्षत्रेणादस्य रघुनामधेयस्य चित्रानक्षत्रेणादस्य मधुसूदन आचार्यनामधेयस्य स्वातिनक्षत्रेणादस्य यतीशनामधेयस्य ज्येष्ठानक्षत्रेणादस्य चेतनकुमारनामधेयस्य कृत्तिकानक्षत्रेणादस्य हेमचन्द्रनामधेयस्य पुष्यानक्षत्रेणादस्य भारती शिवय्यनामधेयस्य पूर्वाषाढानक्षत्रेणादस्य सन्दीप रामचन्द्रनायकनामधेयस्य आश्लेषानक्षत्रेणादस्य रविकुमार तोपननायकनामधेयस्य ज्येष्ठानक्षत्रेणादस्य सुभाषनामधेयस्य धनिष्ठानक्षत्रेणादस्य प्रीतिनाम्न्याः आश्लेषानक्षत्रेणादायाः रचिता राजेश जुल्पीनामधेयस्य शतभिषानक्षत्रेणादस्य भारती चन्द्रशेखरनामधेयनाम्न्याः आर्द्रानक्षत्रेणादायाः प्रभुचिदानन्ददुर्गनामधेयस्य चित्तानक्षत्रेणादस्य ईरप्प नीरळगिनामधेयस्य ज्येष्ठानक्षत्रेणादस्य श्रीशैलमहादेवप्प यरनाळनामधेयस्य मृगशिरानक्षत्रेणादस्य श्रीधरनामधेयस्य चित्तानक्षत्रेणादस्य लिङ्गराज बसवनगौडनामधेयस्य अश्विनीनक्षत्रेणादस्य रविकुमारनामधेयस्य चित्तानक्षत्रेणादस्य ममदानाम्न्याः ज्येष्ठानक्षत्रेणादायाः महेश केपी नामधेयस्य पुष्यानक्षत्रेणादस्य अभिनवनामधेयस्य मृगशिरानक्षत्रेणादस्य भव्यानाम्न्याः अश्विनीनक्षत्रेणादायाः अनुषानाम्न्याः उत्तराषाढानक्षत्रेणादायाः विजयकुमार गाणिगेर्नामधेयस्य मघानक्षत्रेणादस्य मणिकण्ठनामधेयस्य ज्येष्ठानक्षत्रेणादस्य सिद्धार्थनामधेयस्य विशाखानक्षत्रेणादस्य रमेशनामधेयस्य चित्तानक्षत्रेणादस्य हरीश ब्रह्मसमुद्रनामधेयस्य मृगशिरानक्षत्रेणादस्य अनिल नामधेयस्य हरीश नामधेयस्य शतभिषानक्षत्रेणादस्य योगेश नामधेयस्य मूलानक्षत्रेणादस्य श्वेता शरत् नामधेयस्य धनिष्ठानक्षत्रेणादस्य सङ्गनगौडरनामधेयस्य रोहिणीनक्षत्रेणादस्य श्रियान् नामधेयस्य हस्तानक्षत्रेणादस्य रञ्जिता नाम्न्याः अश्विनीनक्षत्रेणादायाः यतिराजनामधेयस्य ज्येष्ठानक्षत्रेणादस्य गौतमी अबकरनामधेयस्य नाम्न्याः आश्लेषानक्षत्रेणादायाः बसवराजनामधेयस्य उत्तराषाढानक्षत्रेणादस्य चिरञ्जीविनामधेयस्य रेवतीनक्षत्रेणादस्य रुद्रमुनीनामधेयस्य रोहिणीनक्षत्रेणादस्य बसवराजनामधेयस्य मूलानक्षत्रेणादस्य शिवशङ्कर शिल्वन्तनामधेयस्य पूर्वाफल्गुनीनक्षत्रेणादायातस्य नागराजनामधेयस्य शतभिषानक्षत्रेणादस्य सुनील नामधेयस्य शतभिषानक्षत्रेणादस्य रमेश नामधेयस्य मघानक्षत्रेणादस्य युवा चेतन नामधेयस्य ज्येष्ठानक्षत्रेणादस्य चन्द्रशेखर नामधेयस्य रेवतीनक्षत्रेणादस्य शरणीय कोडिकुप्पमठनामधेयस्य मूलानक्षत्रेणादस्य चिरन्तनामधेयस्य रेवतीनक्षत्रेणादस्य नितिन्नामधेयस्य अनुराधानक्षत्रेणादस्य योगेशनामधेयस्य मूलानक्षत्रेणादस्य जयप्रकाशनामधेयस्य उत्तराषाढानक्षत्रेणादस्य अनुश्री तोण्टद्यनामधेयस्य पुनर्वसुनक्षत्रेणादस्य वीरण्ण चल्कीनामधेयस्य रोहिणीनक्षत्रेणादस्य धनपाल फिरिङ्गोड् नामधेयस्य
पुनर्सोनक्षत्रे जातस्य यत् दीक्षाय नामधेयस्य मूलानक्षत्रे जातस्य राघवेन्द्र नामधेयस्य स्वाति नक्षत्रे जातस्य आकाश रेड्डी नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य रघुराव नामधेयस्य मृषरा नक्षत्रे जातस्य रचना नाम्न्याः चित्ता नक्षत्रे जातायाः विवेक नामधेयस्य रोहिणी नक्षत्रे जातस्य चिन्मय शर्मणः स्वाति नक्षत्रे जातस्य अन्नपूर्ण महेन्द्रकर नामधेयस्य अश्विनी नक्षत्रे जातस्य अनिता लक्ष्मण खंडेगेल नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य मुनिराज नामधेयस्य मृषरा नक्षत्रे जातस्य बसव नामधेयस्य मूला नक्षत्रे जातस्य लक्ष्मी नाम्न्याः अश्विनी नक्षत्रे जातायाः नवीन नामधेयस्य कृत्तिका नक्षत्रे जातस्य मधु नामधेयस्य वृणी नक्षत्रे जातस्य सुचित्रा नाम्न्याः शतभिषा नक्षत्रे जातायाः रघु नामधेयस्य चित्ता नक्षत्रे जातस्य अर्चना नाम्न्याः पूर्वाषाढ़ा नक्षत्रे जातायाः अथर्व रेयान् नामधेयस्य हस्ता नक्षत्रे जातस्य पुष्पा रमेश नाम्न्याः हस्ता नक्षत्रे जातायाः राघवेन्द्र नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य पल्लवी नाम्न्याः रेवती नक्षत्रे जातायाः वीरभद्रय्य हविनाळ नामधेयस्य आर्द्रा नक्षत्रे जातस्य प्रकाश संगप्प वत्तार नामधेयस्य रोहिणी नक्षत्रे जातस्य श्रीनाथ के नामधेयस्य अश्विनी नक्षत्रे जातस्य हरीश नामधेयस्य पुष्या नक्षत्रे जातस्य महानंदी नामधेयस्य आश्लेषा नक्षत्रे जातस्य विजय कुमार नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य सुनील केपी नामधेयस्य अश्विनी नक्षत्रे जातस्य रंगनाथ नामधेयस्य चित्ता नक्षत्रे जातस्य निशांत नामधेयस्य अनुराधा नक्षत्रे जातस्य चिन्मयी नामधेयस्य रेवती नक्षत्रे जातस्य यादव शर्मा नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अनिल कुमार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य शिवानंद नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य लता नाम्न्याः वृणी नक्षत्रे जातस्य हुसैन खान नामधेयस्य हस्ता नक्षत्रे जातस्य लक्ष्मीकांत नामधेयस्य अश्विनी नक्षत्रे जातस्य ध्रुवंत गौड़ नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य सान्वी गिरीश नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य उमादेवी नाम्न्याः हस्ता नक्षत्रे जातस्य रघुनाथ नामधेयस्य अश्विनी नक्षत्रे जातस्य मूर्ति नामधेयस्य मृषरा नक्षत्रे जातस्य रवीन्द्र नामधेयस्य चित्ता नक्षत्रे जातस्य नवीन नामधेयस्य नवीन चोळेनहಳ್ಳಿ नामधेयस्य अनुराधा नक्षत्रे जातस्य महांतेश पक्कीरप्प तोंगले नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य रेवण्ण नामधेयस्य स्वाति नक्षत्रे जातस्य प्रियांका जंगली नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य वेदवती नाम्न्याः शतभिषा नक्षत्रे जातायाः विनायक नामधेयस्य अश्विनी नक्षत्रे जातस्य सुब्रह्मण्य देवाडिग नामधेयस्य रेवती नक्षत्रे जातस्य विनुता नाम्न्याः रोहिणी नक्षत्रे जातायाः भारती शिवलिंगप्प शेट्टर नामधेयस्य मूला नक्षत्रे धनुराशो जातस्य रश्मि नाम्न्याः उत्तराफल्गुनी नक्षत्रे जातस्य अरविंद मंजुनाथ नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य मिथुन उमेश नायक नामधेयस्य मघा नक्षत्रे जातस्य प्रभुदेव नामधेयस्य मूला नक्षत्रे जातस्य निकिता नाम्न्याः उत्तराभाद्रा नक्षत्रे जातायाः राघवेन्द्र नामधेयस्य हस्ता नक्षत्रे जातस्य विनोद शर्मणः रोहिणी नक्षत्रे जातस्य अभिजित नामधेयस्य अश्विनी नक्षत्रे जातस्य चेतन कुमार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य विजय नामधेयस्य शतभिषा नक्षत्रे जातस्य गिरीश नामधेयस्य अनिष्टा नक्षत्रे जातस्य शशिकुमार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य बाळप्प नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य मनु नामधेयस्य अश्विनी नक्षत्रे जातस्य नंदिनी नागराज नामधेयस्य अनुराधा नक्षत्रे जातस्य वीरेश बसप्प गौडर नामधेयस्य अनुराधा नक्षत्रे जातस्य शेखर नामधेयस्य हस्ता नक्षत्रे जातस्य स्फूर्ति नाम्न्याः रोहिणी नक्षत्रे जातायाः नागेश नामधेयस्य अनुराधा नक्षत्रे जातस्य सतीश नामधेयस्य रेवती नक्षत्रे जातस्य चिक्कय्य नामधेयस्य रेवती नक्षत्रे जातस्य शिबु नामधेयस्य बेबी नाम्न्याः श्रवणा नक्षत्रे जातायाः मनोज गौड़ नामधेयस्य वघा नक्षत्रे जातस्य श्राव्या नाम्न्याः मृषरा नक्षत्रे जातायाः मंजुनाथ नामधेयस्य वघा नक्षत्रे जातस्य महेश शंकरप्प कन्नूर नामधेयस्य रोहिणी नक्षत्रे जातस्य रक्षिता नाम्न्याः चित्ता नक्षत्रे जातायाः चिरन्तन नामधेयस्य रेवती नक्षत्रे जातस्य प्रवीण कुमार नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य तिरुपतय्य नामधेयस्य स्वाति नक्षत्रे जातस्य लोचना नाम्न्याः लक्ष्मी नाम्न्याः वृणी नक्षत्रे जातायाः यल्लप्प नामधेयस्य हस्ता नक्षत्रे जातस्य आर चंद्रप्प नामधेयस्य रेवती नक्षत्रे जातस्य रुद्रेश नामधेयस्य अश्विनी नक्षत्रे जातस्य नागेश नामधेयस्य वघा नक्षत्रे जातस्य रविचंद्र नामधेयस्य अश्विनी नक्षत्रे जातस्य भरतेश धरेश गौड़ नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य संतोष नामधेयस्य शतभिषा नक्षत्रे जातस्य मीरा हुलियगौड़ नामधेयस्य पुनर्सो नक्षत्रे जातस्य जगन्नाथ नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य निर्मला कुमारी नाम्न्याः अनुराधा नक्षत्रे जातायाः
श्रीनिवास प्रेमकिशोर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य सुनील कुमार नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य संतोष कुमार नामधेयस्य शतभिषा नक्षत्रे जातस्य अमरेश हूगार नामधेयस्य उत्तरा फल्गुनी नक्षत्रे जातस्य प्रवीण कुमार नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य रत्ना नाम्याः स्वाति नक्षत्रे जातः हनुम कुरी नामधेयस्य रोहिणी नक्षत्रे जातस्य श्रीनिवास नायक नामधेयस्य अश्विनी नक्षत्रे जातस्य प्रिया नाम्याः स्था नक्षत्रे जातः नटराज नामधेयस्य आर्द्रा नक्षत्रे जातस्य संपत् कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य मीनाश नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य महेश नामधेयस्य मृगशिरा नक्षत्रे जातस्य मंजुनाथयं नामधेयस्य मघा नक्षत्रे जातस्य हरीश नामधेयस्य रेवती नक्षत्रे जातस्य सोमशेखर नामधेयस्य रोहिणी नक्षत्रे जातस्य लिखिता श्रीनाम्याः भरणी नक्षत्रे जातः रामचंद्र नामधेयस्य पुष्या नक्षत्रे जातस्य मंजुनाथ नामधेयस्य श्रवणा नक्षत्रे जातस्य अजय नामधेयस्य श्लेषा नक्षत्रे जातस्य बालचंद्र नामधेयस्य आर्द्रा नक्षत्रे जातस्य शशिधर नामधेयस्य श्रवणा नक्षत्रे जातस्य श्रीकांत नामधेयस्य अनुराधा नक्षत्रे जातस्य राकेश नामधेयस्य स्वाति नक्षत्रे जातस्य वीरेश परिगार नामधेयस्य आश्लेषा नक्षत्रे जातस्य मल्लिकार्जुन विरूपाक्ष तोरलबागी नामधेयस्य श्रवणा नक्षत्रे जातस्य अश्विनी नाम्याः शतभिषा नक्षत्रे जातः प्रीति नाम्याः रेवती नक्षत्रे जातः सोमेश नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मल्लु चलपारि कुप्पड़ नामधेयस्य रोहिणी नक्षत्रे जातस्य प्रदीप नामधेयस्य स्था नक्षत्रे जातस्य श्रीकांत नामधेयस्य अश्विनी नक्षत्रे जातस्य बणिजिगर वीरेश नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य सतीश जय नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य प्रवीण बडिगेर नामधेयस्य चित्ता नक्षत्रे जातस्य रमेश वी नामधेयस्य रोसो नक्षत्रे जातस्य मनुश्री गोविंद पटगार नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य भाग्या कीर्ति नामधेयस्य नाम्याः पूर्वाषाढ़ा नक्षत्रे जातः हेमंत नामधेयस्य अनुराधा नक्षत्रे श्रीगणाशो जातस्य याजित् नामधेयस्य मूला नक्षत्रे जातस्य स्नेहा सुभाष नकाटे नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातः अरुण कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य शिवप्रसाद श्रीमती नामधेयस्य श्रवणा नक्षत्रे जातस्य सिद्धलिंगेश मुरिगेप्प जगळूर नामधेयस्य आश्लेषा नक्षत्रे जातस्य प्रशांत नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य शरण बसवनगौड नामधेयस्य श्रवणा नक्षत्रे जातस्य जितीन विजय कुमार नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य एच जी नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य एच डी स्वामी नामधेयस्य पुष्या नक्षत्रे जातस्य अभिषेक कुमार नामधेयस्य भरणी नक्षत्रे जातस्य यतीश नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य कुमार नामधेयस्य पुष्या नक्षत्रे जातस्य नंदेश पै कल्याणी नामधेयस्य रेवती नक्षत्रे जातस्य हेमावती नाम्याः पुष्या नक्षत्रे जातः भारती नाम्याः मूला नक्षत्रे जातः हव्यश्री नाम्याः पुष्या नक्षत्रे जातः सुरेश नामधेयस्य शतभिषा नक्षत्रे जातस्य पद्माम्बिका नाम्याः मृगशिरा नक्षत्रे जातः संध्या नाम्याः आश्लेषा नक्षत्रे जातः बालकृष्णकाळ नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य मंजुनाथ हनुमंत नामधेयस्य मघा नक्षत्रे जातस्य अंबिका नाम्याः श्री नक्षत्रे जातः शिवकुमार स्वामी नामधेयस्य वृषरा नक्षत्रे जातस्य सक्कुबाई लोकनाथ बंडीवड्र नामधेयस्य स्वाति नक्षत्रे जातस्य मंजुनाथ नामधेयस्य पुष्या नक्षत्रे जातस्य विजयसिंह नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य पल्लवी पाटिल नामधेयस्य सुनी नक्षत्रे जातस्य पवन नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य पद्मनाभ कंपली नामधेयस्य आश्लेषा नक्षत्रे जातस्य धरणी नामधेयस्य नाम्याः पूर्वाषाढ़ा नक्षत्रे जातः श्रीगिरि बाळप्प विराधार पाटिल नामधेयस्य पुनरसो नक्षत्रे जातस्य शिवमूर्ति नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य सिद्धारूढ़ जंबप्प उप्पिन नामधेयस्य मघा नक्षत्रे जातस्य सुनील कुमार नामधेयस्य शतभिषा नक्षत्रे जातस्य सविता नाम्याः शतभिषा नक्षत्रे जातः चंदन नामधेयस्य चित्ता नक्षत्रे जातस्य देवराज श्रीडी नामधेयस्य उत्तरा रेवती नक्षत्रे जातस्य मधु नाम्याः अनुराधा नक्षत्रे वृश्चिकराशो जातः ईशान्वी नाम्याः कृत्तिका नक्षत्रे जातः महादेव स्वामी नामधेयस्य धनिष्ठा नक्षत्रे जातस्य नागेश नामधेयस्य अनुराधा नक्षत्रे जातस्य राजेश नामधेयस्य स्वाति नक्षत्रे जातस्य पूजा यस नामधेयस्य हस्ता नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य रवि स्वा नामधेयस्य अश्विनी नक्षत्रे जातस्य अन्नपूर्णा नाम्याः अल्मिता सत्यनारायण नामधेयस्य कृत्तिका नक्षत्रे जातस्य सौम्या नाम्याः पूर्वाषाढ़ा नक्षत्रे जातः
विनायक हंचिनाळ नामधेयस्य स्वाति नक्षत्रे जातस्य रीतीश नामधेयस्य चित्ता नक्षत्रे जातस्य उदय कुमार नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य कुसुमा नाम्न्याः आर्द्रा नक्षत्रे जाताजाः रामो नामधेयस्य श्रवणा नक्षत्रे जातस्य शिवराज नामधेयस्य श्रवणा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य उल्लास कुमार नामधेयस्य शतभिषा नक्षत्रे जातस्य सुनील अप्पासो राजमानि नामधेयस्य मूला नक्षत्रे जातस्य सत्यानंद नामधेयस्य श्रवणा नक्षत्रे जातस्य मौनेश बडिगेर नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य सावित्री भजंत्री नामधेयस्य चित्ता नक्षत्रे जाताजाः नंदन कुमार नामधेयस्य अनुराधा नक्षत्रे जातस्य प्रदीप नामधेयस्य कृत्तिका नक्षत्रे जातस्य सतीश नारायण गौड नामधेयस्य रोहिणी नक्षत्रे जातस्य नागेन्द्र नामधेयस्य अनुराधा नक्षत्रे जातस्य लिंगराज नामधेयस्य भरणी नक्षत्रे जातस्य गोपाल नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य शशिकला जे नामधेयस्य शतभिषा नक्षत्रे जातस्य श्रीनिवासराज नामधेयस्य श्रवणा नक्षत्रे जातस्य नागरत्ना यन्नामधेयस्य नाम्न्याः अनुराधा नक्षत्रे जाताजाः सुभाष कुलकर्णी नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य शिवानंद मल्लनायक नामधेयस्य श्रवणा नक्षत्रे जातस्य रुक्मिणी रश्मिता नाम्न्याः स्वाति नक्षत्रे जाताजाः लक्ष्मण नामधेयस्य अश्विनी नक्षत्रे जातस्य चंदन किन्नूर नामधेयस्य अश्विनी नक्षत्रे जातस्य महेन्द्र नामधेयस्य आश्लेषा नक्षत्रे जातस्य लोहित नामधेयस्य भरणी नक्षत्रे जातस्य महेश नामधेयस्य मघा नक्षत्रे जातस्य सतीश जनिवार नामधेयस्य कृत्तिका नक्षत्रे जातस्य तुकाराम नामधेयस्य विशाखा नक्षत्रे जातस्य किरण राज नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य मुगुयार नामधेयस्य मूला नक्षत्रे जातस्य शंभुलिंग नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य सोमशेखर नामधेयस्य स्वाति नक्षत्रे जातस्य श्रुति मयि नामधेयस्य श्रवणा नक्षत्रे जातस्य संजय अर्के नामधेयस्य पुनर्वसो नक्षत्रे जातस्य चेतन आर नामधेयस्य अश्विनी नक्षत्रे जातस्य लोकेश नामधेयस्य भरणी नक्षत्रे जातस्य विजय कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य बालो महेन्द्रन नामधेयस्य कृत्तिका नक्षत्रे जातस्य मंजुनाथ नामधेयस्य वृषरा नक्षत्रे जातस्य सुकेश प्रभु नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य मानवी विश्वनाथ मोक्षित नयना लील नामधेयस्य अनुराधा नक्षत्रे जातस्य चिदंबर नामधेयस्य रेवती नक्षत्रे जातस्य लक्ष्मी नाम्न्याः अनुराधा नक्षत्रे जाताजाः मंजुला नाम्न्याः पुष्या नक्षत्रे जाताजाः सावित्री रमेश नामधेयस्य हस्ता नक्षत्रे जातस्य अविनाश नामधेयस्य वृषरा नक्षत्रे जातस्य वेंकटेश शंकरहल्ली नामधेयस्य श्रवणा नक्षत्रे जातस्य सुरेश गे नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य अशोक नामधेयस्य अश्विनी नक्षत्रे जातस्य मंजुला नाम्न्याः स्वाति नक्षत्रे जातस्य दत्तात्रेय शर्मणः शतभिषा नक्षत्रे जातस्य अविनाश नामधेयस्य वृषरा नक्षत्रे जातस्य नागराज नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य मंजुनाथ नामधेयस्य अश्विनी नक्षत्रे जातस्य निष्मिता नाम्न्याः अनुराधा नक्षत्रे जाताजाः तिप्पेस्वामी नामधेयस्य स्वाति नक्षत्रे जातस्य उमा नाम्न्याः रोहिणी नक्षत्रे जाताजाः अरुणा नाम्न्याः कृत्तिका नक्षत्रे जाताजाः ईश्वर कुंभार नामधेयस्य कृत्तिका नक्षत्रे जातस्य शशिकुमार नामधेयस्य श्रवणा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य आश्लेषा नक्षत्रे जातस्य उमेश कृत्तिका नक्षत्रे जातस्य कृष्णप्प नामधेयस्य कृत्तिका नक्षत्रे जातस्य रामदास नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य बसवराज नामधेयस्य मूला नक्षत्रे जातस्य रुद्रेश नामधेयस्य वृषरा नक्षत्रे जातस्य प्रशांत नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य राजेश नामधेयस्य स्वाति नक्षत्रे जातस्य मंजुनाथ नामधेयस्य स्वाति नक्षत्रे जातस्य वीरेश नामधेयस्य पुनर्वसो नक्षत्रे जातस्य कुमार नामधेयस्य विशाखा नक्षत्रे जातस्य रजित कुमार नामधेयस्य शतभिषा नक्षत्रे जातस्य चंद्रशेखर नामधेयस्य स्वाति नक्षत्रे जातस्य भारती कृष्ण नामधेयस्य रोहिणी नक्षत्रे जातस्य महादेव स्वामी नामधेयस्य मघा नक्षत्रे जातस्य वरुण नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य पुष्पा निरंजनमूर्ति नामधेयस्य आश्लेषा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य आश्लेषा नक्षत्रे जातस्य जस्वी नाम्न्याः उत्तराषाढ़ा नक्षत्रे जाताजाः नवमी नाम्न्याः अनुराधा नक्षत्रे जाताजाः दासप्प भीमप्प तंबूरी नामधेयस्य श्रवणा नक्षत्रे जातस्य शिवम्म नाम्न्याः श्रवणा नक्षत्रे जाताजाः सचिन नामधेयस्य पुनर्वसो नक्षत्रे जातस्य प्रतिमा शेट्टी नामधेयस्य चित्ता नक्षत्रे जातस्य रमेश नामधेयस्य भरणी नक्षत्रे जातस्य वीरनगौड पाटिल नामधेयस्य रोहिणी नक्षत्रे जातस्य दर्शन मंजुनाथ नायक नामधेयस्य रेवती नक्षत्रे जातस्य उमेश नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य पुनर्वसो नक्षत्रे जातस्य साईनाथ अशोक माळवाडे नामधेयस्य पुनर्वसो नक्षत्रे जातस्य जगन्नाथ नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य रूपा रुद्रय्य मुद्देन इमर नामधेयस्य
श्रवणानक्षत्रे जातस्य श्वेता नाम्न्याः पूर्वा फल्गुनी नक्षत्रे जातायाः यतीश कुमार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मंजुला के नाम्न्याः वृषनानक्षत्रे जातायाः रंजिता नाम्न्याः पूर्वाभाद्रा नक्षत्रे जातायाः गणेश नामधेयस्य धनिष्ठा नक्षत्रे जातस्य हर्षा डीर् नामधेयस्य DR नामधेयस्य अश्विनी नक्षत्रे जातस्य संतोष अगस्यमणि नामधेयस्य मघा नक्षत्रे जातस्य शोभा नाम्न्याः मृगशिरा नक्षत्रे जातायाः प्रस्तापिनी नाम्न्याः अनुराधा नक्षत्रे जातायाः वीणा नाम्न्याः रोहिणी नक्षत्रे जातायाः राजेश देवाडिग नामधेयस्य अश्विनी नक्षत्रे जातस्य आनंद नामधेयस्य कृत्तिका नक्षत्रे जातस्य हेमलता नाम्न्याः अश्लेषा नक्षत्रे जातायाः उलवप्प परण्णनवर नामधेयस्य मघा नक्षत्रे जातस्य नरसिंह नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य रमेश नामधेयस्य स्वाति नक्षत्रे जातस्य नागेन्द्र कुमार नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य रूपा पाटील नामधेयस्य विशाखा नक्षत्रे जातस्य वेंकटेश हेच नायक नामधेयस्य मृगशिरा नक्षत्रे जातस्य श्यामिनी नाम्न्याः श्रवणा नक्षत्रे जातायाः पूर्णिमा नाम्न्याः पूर्वा भाद्रा नक्षत्रे जातायाः रमेश नामधेयस्य आश्लेषा नक्षत्रे जातस्य विजित कुमार नामधेयस्य चित्ता नक्षत्रे जातस्य हरीश हेच नामधेयस्य मनोजो नक्षत्रे जातस्य गंगाधर नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य सोमशेखर नामधेयस्य पूर्वा भाद्रा नक्षत्रे जातस्य विजयलक्ष्मी कवली नाम्न्याः रोहिणी नक्षत्रे जातायाः मुनिराज हेच के नामधेयस्य मघा नक्षत्रे जातस्य चांदिनी नाम्न्याः पूर्वाषाढ़ा नक्षत्रे जातायाः वसंत कुमार नामधेयस्य श्रवणा नक्षत्रे जातस्य महादेव नामधेयस्य मघा नक्षत्रे जातस्य कार्तिक नामधेयस्य मूला नक्षत्रे जातस्य प्रवीण भट्ट नामधेयस्य स्वाति नक्षत्रे जातस्य श्रीनिवास नामधेयस्य अश्लेषा नक्षत्रे जातस्य शरणबसव गुरेबाळ नामधेयस्य पुष्या नक्षत्रे जातस्य शंकर नामधेयस्य श्रवणा नक्षत्रे जातस्य शिवानंद सिंडूर नामधेयस्य पुष्या नक्षत्रे जातस्य राजेश्वरी नाम्न्याः अनुराधा नक्षत्रे जातायाः तीर्थेश नामधेयस्य विशाखा नक्षत्रे जातस्य सविता नाम्न्याः शतविशा नक्षत्रे जातायाः योगीश मुदिगौड्र नामधेयस्य मूला नक्षत्रे जातस्य अविनाश नामधेयस्य कृत्तिका नक्षत्रे जातस्य श्रीलता नाम्न्याः रेवती नक्षत्रे जातायाः विद्या सुदर्शन नामधेयस्य रोहिणी नक्षत्रे जातस्य संतोष्यं वी नामधेयस्य पूर्वा भाद्रा नक्षत्रे जातस्य हेमंत कुमार नामधेयस्य पुष्या नक्षत्रे जातस्य लोकेश नामधेयस्य अश्विनी नक्षत्रे जातस्य विजय शेट्टी नामधेयस्य श्रवणा नक्षत्रे जातस्य रमेश नामधेयस्य चित्ता नक्षत्रे जातस्य नंदीश नामधेयस्य अनुराधा नक्षत्रे जातस्य प्रवीण कुमार नामधेयस्य हस्ता नक्षत्रे जातस्य चिरंतन रेवती नक्षत्रे जातस्य मनोज नामधेयस्य आर्द्रा नक्षत्रे जातस्य मान्विता नाम्न्याः आश्लेषा नक्षत्रे जातायाः जगदीश नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य बसवलिंग नामधेयस्य कृत्तिका नक्षत्रे जातस्य वेंकटेश नामधेयस्य रोहिणी नक्षत्रे जातस्य यशवंतगौड नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य पुनीत नामधेयस्य हस्ता नक्षत्रे जातस्य शीलावती नाम्न्याः विशाखा नक्षत्रे जातस्य बापूगौड लिंगनगौड नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य नागभूषण नामधेयस्य अनुराधा नक्षत्रे जातस्य भवन कुमार नामधेयस्य अश्विनी नक्षत्रे जातस्य पुनीत नामधेयस्य हस्ता नक्षत्रे जातस्य हंपना ब्याडगी नामधेयस्य नाम्न्याः पुरोसोर नक्षत्रे जातायाः श्रीधरजी नामधेयस्य चित्ता नक्षत्रे जातस्य सुनील नामधेयस्य हस्ता नक्षत्रे जातस्य दीपक नामधेयस्य रेवती नक्षत्रे जातस्य किरण जी नामधेयस्य पुरोसोर नक्षत्रे जातस्य राजश्री नाम्न्याः स्वाति नक्षत्रे जातायाः सुनील नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अभिलाष पवार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अजय कुमार नामधेयस्य स्वाति नक्षत्रे जातस्य विनोद नाम्न्याः सिंहराशौ जातस्य नारायणराव नामधेयस्य मीनराशौ जातस्य प्रीति नाम्न्याः कन्या राशौ जातस्य उत्तरा नक्षत्रे जातस्य ज्योति नाम्न्याः रम्यश्री नाम्न्याः चित्ता नक्षत्रे जातायाः ज्योति नाम्न्याः श्रवणा नक्षत्रे जातायाः रम्या शेट्टी नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य वसंत नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिक राशौ जातस्य विश्वास गौड नामधेयस्य धनिष्ठा नक्षत्रे जातस्य श्रीदेवी सरस्वती नाम्न्याः पुष्या नक्षत्रे जातायाः हस्ता नक्षत्रे जातायाः श्रावणी नाम्न्याः श्रवणा नक्षत्रे मकरराशौ जातायाः अमिता नाम्न्याः धनिष्ठा नक्षत्रे जातायाः प्रदीप नामधेयस्य मघा नक्षत्रे सिंहराशौ जातस्य अशोक हेगड़े नामधेयस्य
मेषराशौ जातस्य धनञ्जयकुमार नामधेयस्य पूराषाढानक्षत्रे धनुराशौ जातस्य चन्द्रानां याः भरणीनक्षत्रे मेषराशौ जातायाः षण्मुखनामधेयस्य रेवतीनक्षत्रे मीनराशौ जातस्य नवीननामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य अशोकनामधेयस्य कृत्तिकानक्षत्रे मेषराशौ जातस्य धनलक्ष्मीनाम्न्याः धनिष्ठानक्षत्रे मकरराशौ जातस्य पद्मावतीनाम्न्याः उत्तराफल्गुनीनक्षत्रे कन्याराशौ जातायाः सिञ्चनानाम्न्याः रेवतीनक्षत्रे मीनराशौ जातायाः मेघनानाम्न्याः पुष्यानक्षत्रे कर्काटकराशौ जातायाः पूजा श्रीगरीनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशौ जातस्य छायानाम्न्याः आर्द्रानक्षत्रे मिथुनराशौ जातायाः चेतन्नामधेयस्य अस्मिन् नक्षत्रे मेषराशौ जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत् क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नव्यवस्थासु मनोवाक्काय कर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह क्षच्छेदधान्यरोप्यपरुष्टेजसोद्रप्तेष्यत्त अन्तहीनसख्यसुतत्यागदारविकृत मातृद्रोह पितृद्रोह गोद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आततायित्वबोधपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादिविशुद्धभक्षनिमित्तानां गार्हस्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रता सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतां त्रिपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रहपूर्णप्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहायागमहाप्रायश्चित्तमङ्गलशिवाराधनं कर्म करिष्ये आचार्यद्वारा कारयिष्ये। ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदानिशगुंसिषद्विश्वे देवास्तु उक्तवाचः पृथिवीमातर्म्बामाखिगुंसेर्मधुपरिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम।